नमोऽस्य श्रीगुरुगीतास्तोत्रमन्त्रस्य भगवान् सदाशिवऋषिः नानाविधानि छन्दांसि श्रीगुरु परमात्मा देवता हम भी जम सशक्ति क्रम किलका श्री गुरु प्रसाद सिद्धार्थे जपे योगा हंसाभ्यां परिवृत्तपत्रकमले दिव्ये जगत्कारणे विश्वोत्कीर्णमनेकदेहनिलये स्वच्छन्दमात्मेच्छया तद्योत्थं वदशाम्भवं तु चरणां दीपाङ्कुरग्राहिणम् प्रत्यक्षाक्षरविग्रहं गुरुपदं ध्यायेद्विभुं शाश्वतम् मम चतुर्विधा पुरुषार्थसिद्ध्यर्थे जपे योगः सुत उवाच कैलासशिखरे रम्ये भक्तिसन्धाननायका प्रणम्य पार्वती भक्त्या शङ्करं पर्यपृच्छता श्रीदेवी उवाच ॐ नमो देवदेवेश परात्परजगद्गुरो सदाशिव महादेवा गुरुदीक्षां प्रदेमे केनामार्गेण भो स्वामी देहि ब्रह्ममयो भवेत् त्वं कृपां कुरु मे स्वामी नमामि चरणं तव ईश्वर उवाच मम रूपासि देवी त्वं त्वत्प्रीत्यार्थं वदाम्यहम् लोकोपकारकप्रश्नो न केनापि कृतः पुरा दुर्लभं त्रिषु लोकेषु तच्छृणुष्व वदाम्यहम् गुरुं विना ब्रह्म नान्यत् सत्यं सत्यं वराम्ये वेदशास्त्रपुराणानि इतिहासादिकानि च
श्रुतिरुच्चाटनादिकम् शैव शाक्तागमादीनि अन्यानि विविधानि च अपभ्रंशकराणि जीवानां भ्रान्तचेतसा यज्ञव्रतं तपोदानं जपस्तीर्थं तथैव च गुरुतत्त्वमविज्ञाय मूढास्ते चरते जनाः गुरुर्बुद्ध्यात्मनो नान्यत् सत्यं सत्यं न संशयात् तल्लभार्थं प्रयत्नस्तु कर्तव्यो हि मनीषिभिः गूढविद्या जगन्माया देहे च ज्ञानसम्भवा उदयो यत् प्रकाशेन गुरुशब्देन कथ्यते सर्वपापविशुद्धात्मा श्रीगुरो पादसेवना देहि ब्रह्मा भवेद्यस्मात् त्वत्कृपार्थं वदामि गुरुपादाम्बुजं स्मृत्वा जलं शिरसि धारयेत् सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसा गुरुपादोदकं संयात् संसारार्णवतारकम् अज्ञानमूलहरणं जन्मकर्मा निवारणा ज्ञानवैराग्यसिद्ध्यार्था गुरुपादोदकं पिबेत् गुरोपादोदकं पीत्वा गुरोरुच्छिष्टभोजना गुरुमूर्ते सदा ध्यानम् गुरुमन्त्रं सदा जपेत् काशीक्षेत्रं तन्निवासो जाह्नवीचरणोदका गुरुर्विश्वेश्वरा साक्षात् तारकं ब्रह्मनिष्ठितम् गुरोपादोदकं यत् गया सुक्षयो वटा तीर्थराज प्रयागश्च गुरुमूर्त्यै नमो नमः गुरुमूर्तिं स्मरे नित्यं गुरुनाम सदा जपेत् गुरोराद्यं प्रकुर्विता गुरोरन्यं न भावयेत्
प्राप्यते तत्प्रसादता गुरोर्ध्यानं सदा कुर्यात् कुलस्त्री स्वपतेर्यथा। स्वाश्रमं च स्वजातिं च स्वकीर्तिपुष्टिवर्धना एतत् सर्वं परित्यज्य गुरोरञ्जनभावम्। अनन्याश्चिन्तयन्तो मां सुलभं परमं पदम् तस्मात् सर्वप्रयत्नेन गुरोराराधनं कुरु। त्रैलोक्ये स्फुटवक्तारो देवाद्यसुरपन्नगाः गुरुवक्त्रास्थिता विद्या गुरुभक्त्या तु लभ्यते। कुकारस्त्वन्धकारश्च ऋकारस्तेज उच्यते अज्ञानग्रासकं ब्रह्म गुरुरेव न संशयः। कुकार प्रथमो वर्णो मायाति गुणभास्का ऋकारो द्वितीयो ब्रह्मा माया भ्रान्ति विनाशना। एवं गुरुपदं श्रेष्ठं देवानामपि दुर्लभम् गणैश्चैव गन्धर्वैश्च प्रपूज्यते। ध्रुवं तेषां च सर्वेषां नास्ति तत्त्वं गुरो पराम् आसनं शयनं वस्त्रं भूषणं वा नादिकम्। साधकेन प्रदातव्यं गुरुसन्तोषकारकम् गुरोराराधनं कार्यं स्वजीवित्वं निवेदय। कर्मणा मनसा वाचा नित्यं आराधयेद् गुरु दीर्घदण्डं नमस्कृत्य निर्लज्जो गुरुसन्निधा। शरीरम् इन्द्रियं प्राणान् सद्गुरुभ्यो निवेदयेत् आत्मदारादिकं सर्वं सद्गुरुभ्यो निवेदयेत्। कृमिकीटभस्मविष्ठा दुर्गन्धिमलमूत्रका श्लेष्मरक्तं त्वचा मांसं वञ्चयेन वरामहे। संसारवृक्षमारुता पतन्तो नरकार्णवे येन चैवोद्धृतः सर्वे
तस्मै श्री गुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुरेव परब्रह्मा तस्मै श्री गुरवे नमः। हेतवे जगतामेव संसारार्णवसेतवे प्रभवे सर्वविद्यानां शम्भवे गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। त्वं पिता त्वं च मे माता त्वं बन्धुस्त्वं च देवता संसारप्रतिबोधार्थं तस्मै श्रीगुरवे नमः। यत्सत्येन जगत्सत्यं यत्प्रकाशेन भाति यदानन्देन नन्दन्ति तस्मै श्रीगुरवे नमः। यस्य स्थित्या सत्यमितं यद्भाति भानुरूपता प्रियं पुत्रादियद्विद्या तस्मै श्रीगुरवे नमः। येन चेत्तायते इदं चित्तं चेत्तयते नया जाग्रत्स्वप्नसुषुप्त्यादि तस्मै श्रीगुरवे नमः। यस्य ज्ञानातीतं विश्वं न दृश्यं न भेदता सत्येकरूपरूपाय तस्मै श्रीगुरवे नमः। यस्यामत्तं तस्य मत्तं मत्तं यस्य न वेदसा अनन्यभावभावाय तस्मै श्रीगुरवे नमः। यस्य कारणरूपस्य कार्यरूपेण भाति कार्यकारणरूपाय तस्मै श्रीगुरवे नमः। नानारूपमिदं सर्वं न केनाप्यस्ति भिन्नता कार्यकारणता चैव तस्मै श्रीगुरवे नमः। यदङ्घ्रिकमलद्वन्द्वं द्वन्द्वतापनिवारकं तारकं सर्वदा पदाभ्यो श्रीगुरु प्रणमाम्यहम्। शिवे कृते गुरुस्त्राता गुरौ कृते शिवो नहि तस्मात् सर्वप्रयत्नेन श्रीगुरुं शरणं व्रजे।
वन्दे गुरुपदद्वन्द्वं वाङ्मनश्चित्तगोचरम् श्वेतरक्तप्रभाभिन्नं शिवशक्त्यात्मकं परम् कुकारं च गुणातीतं ऋकारं रूपवर्जितं गुणातीतस्वरूपं च यो दद्यात् स गुरुस्मृतः अत्रिनेत्रः सर्वसाक्षी अचतुर्बाहुरच्युतः अचतुर्वदनो ब्रह्मा श्रीगुरुकथितप्रिये अयं मायाञ्जलिर्बद्धो दयासागरवृद्धये यदनुग्रहतो जन्तुश्चित्रसंसारमुक्तिभाग् श्रीगुरो परमं रूपं विवेकचक्षुषोमृतं मन्दभाग्यान् पश्यन्ति अन्धा सूर्योदयं यथा श्रीनाथचरणद्वन्द्वं यस्यां दिशि विराजते तस्यै दिशे नमस्कुर्यात् भक्त्या प्रतिदिनं प्रिये तस्यै दिशे सततमञ्जलिरेष आर्ये प्रक्षिप्यते मुखरितो मधुभैर्बुधैश्च जागर्ति यत्र भगवान् गुरुचक्रवर्ती विश्वोदय प्रलयनाटक नित्यसाक्षी श्रीनाथारि गुरुत्रयं गणपतिं पीठत्रयं भैरवं सिद्धौघं बटुकत्रयं पदयुगं द्युतिक्रमं मण्डलम् वीराङ्ग्यश्च चतुष्टषष्टिनवकं वीरावलिपञ्चकम् श्रीमन्मालिनी मन्त्रराजसहितं वन्दे गुरोर्मण्डलम् अभ्यस्तैः सकलैः सुदीर्घमनिलैः व्याधिप्रदैर्दुष्करैः प्राणायामशतैरनेककरणैर्दुःखात्मकैर्दुर्जयैः यस्मिन्नभ्युदिते विनश्यति बली वायुः स्वयं तत्क्षणात् प्राप्तुं तत्सहजं स्वभावमनीशं सेवध्वम् एकं स्वदेशिकस्यैव शरीरचिन्तनं भवेत् अनन्तस्य शिवस्य चिन्तनं स्वदेशिकस्यैव च नाम कीर्तनं भवेदनन्तस्य शिवस्य कीर्तनम् यत्पादरेण कणिका कापि संसारवारिधे सेतुबन्धाय तेनातं देशिकं तम् उपास्महे
यस्मादनुग्रहं लब्ध्वा महदाज्ञानमुत्सृजे तस्मै श्रीदेशिकेन्द्राय नमश्चाभीष्टसिद्धाये। पारब्जं सर्वसंसार दावानलविनाशकम् ब्रह्मरन्ध्रे सिताम्भोजा मध्यस्थं चन्द्रमण्डले। अकतारित्रिरेखाब्जे सहस्रदलमण्डले हंसपार्श्वत्रिकोणे च स्मरेत्तन्मध्यगङ्गुरु। सकला भुवनसृष्टि कल्पिता शेषपुष्टि निखिला निगमदृष्टि सम्पराव्याप्तदृष्टि। अवगुणा परिमाष्टिस् तत्परार्थैकदृष्टि पवगुणा परमेष्टिर्मोक्षमार्गैकदृष्टिः। सकला भुवनरङ्ग स्थापनास्तम्भयष्टि सकरुणारसावृष्टिस्तत्त्वमाला समष्टिः। सकलसमया सृष्टि सच्चिदानन्ददृष्टि निवसतु मयि नित्यां श्रीगुरोर्दिव्यदृष्टिः। अग्निशुद्धा समं तात ज्वालापरिचकादिया मन्त्रराजमिमं मन्ये अहनिशं भातिमुत्थितः। तदेचत्ति तनयचत्ति तद्दूरे तत्समीपके तरन्तरस्य सर्वस्य तद् सर्वस्य भायता। अजोऽहम् अजरोऽहं च अनादिनित्यनस्वयम् अविकारश्चिदानन्द अनियान् महतो महान्। अपूर्वानम्बरं नित्यं स्वयं ज्योतिर्निरामया विरजं परमाकाशं ध्रुवम् आनन्दमव्ययम्। श्रुतिप्रत्यक्षमैत्रेयम् अनुमानश्चतुष्टयम् यस्य चात्मतपो वेद देशिकं च सदा स्मरेत्। मननं यद्भवं कार्यं तद्वदामि महामते साधुत्वं च मया दृष्ट्वा त्वयि तिष्ठति साम्प्रतम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरम् तत्परं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वशुद्धिशिरोरत्ना विराजितपदाम्बुजा वेदान्ताम्बुजसूर्यो यस्तस्मै श्रीगुरवे नमः।
यस्य स्मरणमात्रेण ज्ञानमुत्पद्यते स्वयं य एव सर्वसम्प्राप्तिस्तस्मै श्रीगुरवे नमः। चैतन्यं शाश्वतं शान्तं व्योमातीतं निरञ्जनं नादबिन्दुकलातीतं तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं चैव तथा चैव चराचरं व्याप्तं येन जगत् सर्वं तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारुद्धस्तत्त्वमाला विभूषिता भुक्तिमुक्तिप्रदातायस्तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्ता सर्वकर्मविदायिने स्वात्मज्ञानप्रभावेन तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वं ज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथ श्रीजगन्नाथ मद्गुरु श्रीजगद्गुरु ममात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोपदम् मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। गुरुरातिर्नातिश्च गुरु परमदैवता गुरो परतरं नास्ति तस्मै श्रीगुरवे नमः। सप्तसागरपर्यन्ता तीर्थस्नानादिकं फलं गुरोरङ्घ्रिपयो बिन्दुसहस्रांशेन दुर्लभम्। हरौरुष्ठे गुरुस्त्राता गुरौरुष्ठेन कश्चन तस्मात् सर्वप्रयत्नेन श्रीगुरुं शरणं व्रजे। गुरुरेव जगत् सर्वं ब्रह्मा विष्णु शिवात्मकम् गुरो परतरं नास्ति तस्मात् सम्पूजयेत् गुरु। ज्ञानं विज्ञानसहितं लभ्यते गुरुभक्तिता गुरो परतरं नास्ति ध्येयसा गुरुमार्गिभिः। यस्मत् परतरं नास्ति नेति नेतीति वै श्रुतिः मनसा वचसा चैव नित्यमाराधयेत् गुरुम्। गुरो कृपा प्रसादेन ब्रह्मा विष्णु सदाशिवा समर्था प्रभवादौ च केवलं गुरुसेवा।
देवकिन्नरगन्धर्वः पितरो यक्षचारणा मुनयोऽपि न जानन्ति गुरुशुश्रूषणे महाहंकारगर्वेण तपोविद्याबलन्विता संसारकुहरावर्ते घतयन्त्रे यथा गतः न मुक्ता देव गन्धर्वा पितरो यक्षकिन्नरा ऋषय सर्वसिद्धाश्च गुरुसेवा पराङ्मुखाः ध्यानं शृणु महादेवी सर्वानन्दप्रदायका सर्वसौख्यकरं नित्यां भुक्तिमुक्तिविधायकम् श्रीमत्परब्रह्म गुरुं स्मरामि श्रीमत्परब्रह्म गुरुं वदामि श्रीमत्परब्रह्म गुरुं नमामि श्रीमत्परब्रह्म गुरुं भजामि ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि नित्यं शुद्धं निराभासं निराकारं निरञ्जनं नित्यबोधं चिदानन्दं गुरुं ब्रह्मा नमाम्यहम् हृदम्बुजे कर्णिकमध्यसंस्थे सिंहासने संस्थितदिव्यमूर्ति ध्यायेद् गुरुं चन्द्रकलाप्रकाशं चित्पुस्तकाभीष्टवरं ददातु श्वेताम्बरं श्वेतविलेपपुष्पं मुक्ताविभूषमुरितं द्विनेत्रं वामाङ्कपित्तस्थितदिव्यशक्ति मन्दस्मितं सान्द्रकृपानिधानम् आनन्दमानन्दकरं प्रसन्नां ज्ञानस्वरूपनिजबोधयुक्तां योगीन्द्रमिद्यां भवरोगवैद्यां श्रीमद्गुरुनित्यमहं नमामि यस्मिन् सृष्टिस्थितिध्वंसा निग्रहानुग्रहात्मकं कृत्यं पञ्चविधं शश्वद्भासते तं नमाम्यहम् प्रातःशिरस्य शुक्लब्जे द्विनेत्रं द्विभुजं गुरुं वराभययुतं शान्तं स्मरेतां नामपूर्वकम् न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं
Shivasasanata, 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 Shivasasanata. Idameva Shivam, Tvidameva Shivam, Tvidameva Shivam, Tvidameva Shivam. Mama Shasanato, Mama Shasanato, Mama Shasanato, Mama Shasanata. Evam Vidham Gurum Dhyatva Jnanam Utpadyate Swayam Tat Sadguru Prasadena Mukto Hamiti Bhavaya. Guru Darshita Margena Manashuddhim Takarayet Anityam Khandayet Sarvam Yakim Chidatamagocharam Yeyam Sarvaswarupam Cha Jnanam Cha Mana Uchate Jnanam Jayasamam Kuryam Nanyat Panta Dvitiyakaha. Evam Shutva Mahadevi Guru Nindam Karotiya Sayati Narakam Goram Yavachandra Divakaram Yavat Kalpantako Dehas Tavadeva Guru Smaret Guru Lopo Nakartavya Swachando Yativa Bhave. Hunkarena Navaktavyam Pragnai Shishaikatanchana Gurorakrena Vaktavyam Asatyam Cha Kadachana. Gurum Tvam Kritya Hum Kritya Gurum Nirjitya Vatata Aranye Nirjale Deshe Sabhaveda Brahma Rakshasaha. Munibhi Pannagairvapi Surairvashapito Yati Kalamrityu Bhayadvapi Guru Rakshati Parvati. Ashakta hi Suradyascha Ashakta Munayastata Guru Shapena Te Shikram Kshayam Yanti Na Samshayaha. Mantra Rajamidam Devi Gururityakshara Tvayam Smriti Vedartha Bhakyena Guru Sakshat Param Padam. Shruti Smriti Avidnaya Kevalam Guru Sevaka Devai Samyasina Prokta Ittare Veshadhaya. Nityam Brahma Nirakaram Nirgunam Bodhayet Param Sarvam Brahma Nirabhasam Dipo Dipantaram Yatha. Guru Kripa Prasadena Atmaramam Nirikshayet Anena Guru Margena Svatmajnanam Pravartate. Abrahmastamba Paryantam Paramatma Swarupakam Sthavaram Jangamam Chaiva Pranamami Jagan.
सच्चिदानन्दं वेदातीतं सदा गुरु नित्यं पूर्णं निराकारं निर्गुणं स्वात्मसंस्थितम् परात् परतरं ध्येयं नित्यमानन्दकारकम् हृदयाकाशमध्यस्थं शुद्धस्फटिकसन्निधम् स्फटिकाप्रतिमारूपं दृश्यते दर्पणे यथा तदात्मनिश्चिदाकारम् आनन्दं सोऽहमित्युता अङ्गुष्ठमात्रपुरुषां ध्यायातश्चिन्मयं हृदि तत्र स्फुरति भावो या शृणुतं कल्पयाम्यहम् अगोचरं तथा गम्यं नामरूपाविवर्जितं निःशब्दं तद्विजानीयात् स्वभावं ब्रह्मभारती यथा गन्धः स्वभावेन कर्पूरकुसुमादिषु शीतोष्णादिस्वभावेन तथा ब्रह्म च शाश्वतम् स्वयं तत्ताविदो भूत्वा स्थातव्यं यत्र कुत्रचित् कितब्रह्मरभतत्र ध्यानं भवति तादृशम् गुरुध्यानं तथा कृत्वा स्वयं ब्रह्ममयो भवेत् पिण्डे पदे तथा रूपे मुक्तो सानत्र संशयः श्री पार्वती उवाच पिण्डं कुरु महादेव परं किं समुदाहृतं रूपातीतं च रूपं किमित्तव्याख्याहि शङ्करा श्रीमादेवाच पिण्डं कुण्डलिनी शक्ति परमहंसमुदाहृतं रूपं बिन्दुरिति ज्ञेयं रूपातीतं निरञ्जनम् पिण्डे मुक्ता पदे मुक्ता रूपे मुक्ता वरानने रूपातीते तु ये मुक्तास्ते मुक्ता नत्र संशयः स्वयं सर्वमयो भूत्वा परं तत्त्वं विलोकयेत् परात् परतरं नान्यत् सर्वमेतं निरालयम् तस्यावलोकनं प्राप्य सर्वसङ्गविवर्जिता एकाकिनिस्पृहः शान्तस्तिष्ठसे तत्प्रसादतः लब्धं वाथ न लब्धं वा स्वल्पं वा बहुलं तथा निष्कामेनैव भोक्तव्यं सदा सन्तुष्टचित्तसा सर्वज्ञ परमित्याहुर्देहि सर्वमयो बुधा
सदानंद सदा शांतो रमते यत्र कुत्रचित् यत्रैव तिष्ठते सोऽपि सदेश पुण्यभाजना मुक्तस्य लक्षणं देवी तवाग्रे कथितं मया। उपदेशस्तथा देवी गुरुमार्गेण मुक्तिदा गुरुभक्तिस्तथा ध्यानं सकलं तव कीर्तितम्। अनेन यत् भवेत् कार्यं तद्वदामि महामते लोकोपकारकं देवी लौकिकं तु न भावये। लौकिकात् कर्मणो यान्ति ज्ञानहीना भवर्णवान् ज्ञानी तु भावयेत् सर्वं कर्म निष्कर्म यत्कृतम्। इदं तु भक्तिभावेन पठते शृणुते यदि लिखित्वा तत्प्रदातव्यं तत्सर्वं सफलं भवेत्। गुरुगीतात्मकं देवी शुद्धतत्त्वं मयोदितं भवव्याधिविनाशार्थं स्वयमेव जपेत् सदा। गुरुगीताक्षरैकं तु मन्त्रराज्यमिमं जपेत् अन्ये च विविधा मन्त्रा कलां नार्हन्ति चोदुषी। अनन्तफलमाप्नोति गुरुगीता जपेन तु सर्वपापप्रशमनं सर्वदारिद्र्यनाशनम्। कालमृत्युभयहरं सर्वसङ्कटनाशनं यक्षरक्षसभूतानां चोरव्याघ्रभयापहम्। महाव्याधिहरं सर्वं विभूतिसिद्धिदं भवेत् अथवा मोहनं वश्यं स्वयमेव जपेत् सदा। वस्त्रासने च दारिद्र्यं पाषाणे रोगसम्भवात् मेदिन्यां दुःखमाप्नोति कष्टे भवति निष्फला। कृष्णार्जुनज्ञानसिद्धिर्मोक्षाश्रयव्याघ्रचर्मणि कुशासने ध्यानसिद्धि सर्वसिद्धिस्तु कम्बले। कुशैर्वा दुर्वया देवी आसने शुभ्रकम्बले उपविश्य ततो देवी जपेदेकाग्रमानसः। ध्येयं शुक्लं च शान्त्यर्थं वशे रक्तासनं प्रिये अभ्यचारे कृष्णवर्णं पीतवर्णं धनागमे। उत्तरे शान्तिकमस्तु वशे पूर्वामुखो जपेत् दक्षिणे मारणं प्रोक्तं पश्चिमे च धनागमः। मोहनं सर्वभूतानां बन्धमोक्षकरं भवेत् देवराजप्रियकरं सर्वलोकवशं भवेत्।
सर्वेषां स्तम्भनकरं गुणानं च विवर्धनं दुष्कर्मनाशनं चैव सुकर्मसिद्धिदं भवेत्। असिद्धं साधयेत् कार्यं नवग्रहाभयापहं दुःस्वप्ननाशनं चैव सुस्वप्नफलदायकम्। सर्वशान्तिकरं नित्यं तथावन्ध्यासुपुत्रदाम् अवैधव्याकरं स्त्रीणां सौभाग्यदायकं सदा। आयुरारोग्यमैश्वर्या पुत्रपौत्रप्रवर्धना अकामत्तस्त्रीर्धवा जपान्मोक्षमवाप्नुया। अवैधव्यं सखामतु लभते चान्यजन्मनि सर्वदुःखभयं विघ्नं नाशये च पहारकम्। सर्वबाधाप्रशमनं धर्मार्थकाममोक्षतां यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम्। कामितस्य कामधेनु कल्पनाकपपादपा चिन्तामणिश्चिन्तितस्य सर्वमङ्गलकारकम्। मोक्षहेतुर्जपे नित्यं मोक्षश्रियम् अवाप्नुयात् भोगकामो जपेद्यो वै तस्य कामफलप्रदम्। जपेच्चाक्तश्च सरश्च गानपत्यश्च वैष्णवा शैवश्च सिद्धिदं देवी सत्यं सत्यं न संशयः। अथ काम्यजपे स्थानं कथयामि वरानने सागरे वा सरतीरे अथवा हरिहराय। शक्तिदेवालये गोष्ठे सर्वदेवालये शुभे वटे च धातृमूले वा मठे वृन्दवने तथा। पवित्रे निर्मले स्थाने नित्यानुष्ठानतोऽपि वा निर्वेदनेन मौनेन जपामृतं समाचरेते। श्मशाने भयभूमौ वटामूलान्तिके तथा सिद्ध्यन्ति धौतरे मूले चुक्तवृक्षस्य सन्निधा। गुरुपुत्रो वरं मूर्खस्तस्य सिद्ध्यन्ति नान्यथा शुभकर्माणि सर्वाणि दीक्षाव्रततपांसि च। संसारमलनाशायितं भवपाशनिवृत्तये गुरुगीताम्बसि स्नानं तत्त्वज्ञा कुरुते सदा। स एव च गुरु साक्षात् सदा सद्ब्रह्मविद्यमान्
तस्य स्थानानि सर्वाणि पवित्राणि न संशयः। सर्वशुद्धा पवित्रो सा स्वभावद्यत्र तिष्ठति तत्र देवगणाः सर्वे चित्रेऽपि ते वसन्ति। आसनस्थः शयानो वा गच्छंस्तिष्ठन् वदानपि अश्वारूढो गजारूढः सुप्तो वा जागृतोऽपि वा। शुचिस्मंश्च सदा ज्ञानी गुरुगीता जपेन तु तस्य दर्शनमात्रेण पुनर्जन्म न विद्यते। समुद्रे च यथा तोयं क्षीरे क्षीरं घृते घृतं भिन्ने कुम्भे यथाकाशस्तथात्मा परमात्मा। तथैव ज्ञानी जीवात्मा परमात्मनि लीयते ऐक्येन रमते ज्ञानी यत्र तत्र दिवानिशम्। एवं विद्धो महामुक्ता सर्वदा वर्तते बुधा तस्य सर्वप्रयत्नेन भावभक्तिं करोति यः। सर्वसन्देहरहितो मुक्तो भवति पार्वती भुक्तिमुक्तिद्वयं तस्य जिह्वाग्रे च सरस्वती। अनेन प्राणिनः सर्वे गुरुगीता जपेन तु सर्वसिद्धिं प्राप्नुवन्ति भुक्तिमुक्तिं न संशयः। सत्यं सत्यं पुनः सत्यं धर्म्यां सांख्यमयोदितां गुरुगीता समं नास्ति सत्यं सत्यं वदामि। एको देव एक धर्मा एकनिष्ठा परं तपा गुरो परत्तरं नान्या नास्ति तत्त्वं गुरो परम्। माता धन्या पिता धन्यो धन्यो वंशकुलं तथा धन्या च वसुधा देवी गुरुभक्ति सुदुर्लभा। शरीरमिन्द्रियं प्राणश्चर्दस्वज्जन बान्धवा माता पिता कुलं देवी गुरुदेवा न संशयः। आकल्पजन्मना कोट्या जपवृत्ता तपक्रिया तत्सर्वं सफलं देवी गुरुसन्तोषमात्रतः। विद्या तपो बलेनैव मन्दभाग्यश्च ये नराः गुरुसेवां न कुर्वन्ति सत्यं सत्यं वदामि। ब्रह्मा विष्णु महेशश्च देवर्षि पितृकिन्नराः
सिद्धाचारणयक्षश्च अन्येऽपि मुनयो जनाः। गुरुभावपरं तीर्थम् अन्यतीर्थं निरर्थकम् सर्वतीर्थाश्रयं देवी पादान्विष्टं च वर्तते। जपेन जयमाप्नोति चानन्तफलमाप्नुयात् हीनकर्मत्यजन् सर्वान् स्थानानि चागमानि च। जपं हीनासनं कुर्वन् हीनकर्मा फलप्रदाम् गुरुगीतं प्रयामे वा संग्रामे रिपुसङ्कटे। जपं जयम् अवाप्नोति मरणे मुक्तिदायकम् सर्वकर्म च सर्वत्र गुरुपुत्रस्य सिद्ध्यते। इदं रहस्यं न वाच्यं तवाग्रे कथितं मया सुगोप्यं च प्रयत्नेन ममार्थं च प्रियस्ते। स्वामी मुख्या गणेशादि विष्णुवादिनं च पार्वती मनसापि न वक्तव्यं सत्यं सत्यं वदामि। अतीव पक्वचित्ताय श्रद्धा भक्तियुताय च प्रवक्तव्यमिदं देवी ममापमासि सदापि। अभक्ते वञ्चके दुर्ते पाकन्दे नास्तिके नरे मनसापि न वक्तव्या गुरुगीता कदाचन। संसारसागरसमुद्धरणैकमन्त्रं ब्रह्मादिदेवमुनिपूजितसिद्धमन्त्रं दारिद्र्यदुःखभवरोगविनाशमन्त्रं वन्दे महाभयहरं गुरुराजमन्त्रम्। इति श्रीस्कन्दपुराणे उत्तरखण्डे ईश्वर-पार्वती संवादे गुरुगीता समाप्ता। श्री गुरुदेव